रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनो सिञ्जने कृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम्। पञ्चपादपपुष्पगन्ध पदाम्बुजद्वयशोभितं फाललोचन जातपावक दग्धमन्मथविग्रहं भस्मदिग्धकळेबरं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम्। मत्तवारणमुख्यचर्म कृतोत्तरीयमनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गशीकर सिक्तशुभ्रजटाधरम् चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम्। यक्षराजसखं भगाक्षहरं भुजङ्ग विभूषणं शैलराजसुतापरिष्कृत चारुवामकलेबरं श्वेलनीलगलं परश्वध धारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम्। कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम्। भेषजं भवरोगिणाम् अखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति मह्यमः। चन्द्रशेखर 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 पाहि मां
चन्द्रशेखर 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 रक्ष माम् भक्तवात्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परमप्रमेयमनूत्तमं सोमवारिणभूहुताशන सोमपानिलखाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमपि प्रपञ्चमशेष लोकनिवासिनं क्रीडयन्तमहर्निशं गणनागयूधसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् मृत्युभीतमृकण्डसूनु कृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्नहि तस्य मृत्युभयं भवेत् पूर्णमायुररोगताम् अखिलार्थसम्पदमादरम् चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्रतः चन्द्रशेखर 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 पाहि मां चन्द्रशेखर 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 रक्ष माम् इति श्रीमार्कण्डेयकृत चन्द्रशेखराष्टकं సంపూర్ణం। వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి।